स्वयं संभवत परमः पुमानयो गोविन्दमाद्य पुरुषं तमहं भजामि। यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिष्वशेष वसुधादि विभूति भिन्नं तद्ब्रह्म निष्कलमनन्तमशेषभूतं गोविन्दमाद्य पुरुषं तमहं भजामि। माया हि यस्य जगदण्ड शतानि सूते त्रैगुण्यतर विषय वेद वितायमाना सत्त्वावलम्बि परसत्त्वं विशोकसत्त्वं गोविन्दमाद्य पुरुषं तमहं भजामि। आनन्दचिन्मय रसात्मतया मनसो य प्राणिनां प्रतिफलम् असमर्पमुपेत्य लीलायुतेन भुवनानि जयत्यजस्रम् गोविन्दमाद्य पुरुषं तमहं भजामि। गोलोकनाम्नि निजधाम्नि कले च तस्य देवी महेश हरिधाम सुतेषु तेषु एते प्रभावनिचया विहितास्य येन गोविन्दमाद्य पुरुषं तमहं भजामि। सृष्टि स्थिति प्रलय साधन शक्तिरेका थायेव यस्य भुवनानि विभज्य दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमाद्य पुरुषं तमहं भजामि। क्षीरं यथा दधिविकार विशेषयोगात् संजायते न हि तथा पृथगस्ति हेतु यस्यापि तथा समुपैति कार्यात् गोविन्दमाद्य पुरुषं तमहं भजामि। देवादिदेव हि दशान्तरमभ्युपेत्य देवायते विविध हेतु समान धर्मा यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमाद्य पुरुषं तमहं भजामि। यः कारणार्णव जले भजति स्म योग एकामनन्त जगदन्द सरोमगोप आधार शक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमाद्य पुरुषं तमहं भजामि। यस्यैकन्यसे सकालमथावलम्ब्य जीवन्ति लोम विलजा जगदण्डनाथा विष्णुर्महान् सह्यस्य कलाविशेषो गोविन्दमाद्य पुरुषं तमहं भजामि। भास्वान्यभास्म सकलेषु निजेषु तेजा श्रियं कियत्र प्रलयस्य विवत्वदत्र रामायेषु जगदण्डनिधानकर्ता गोविन्दमाद्य पुरुषं तमहं भजामि। यदपादपल्लवयुगं विनिधाय कुम्भ वन्दे गणाम समये सगणाधिराजा विघ्नान् विहन्तु मलमस्य जगत्त्रयस्य गोविन्दमाद्य पुरुषं तमहं भजामि। अग्निर्मही गगनमम्बुमरोच शब्द कालस्तथात्मनसति जगत्त्रयानि यस्मात् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमाद्य पुरुषं तमहं भजामि। यच्चक्षुरेषु सविता